देवी अथर्वशीर्ष सादर करते श्री आनंद बाकरे गुरुजी नाला सोपारा। देवी अथर्वशीर्षम ओम श्री गणेशाय नमः। ओम भद्रं गरुणे विष्णुयाम देवा भद्रं पश्येमा क्षभिर्यशक्राः स्थिरैरङ्गे सुष्ठवांसस्तनूभिर्व्योषेम देवही तञ्जदायुः। ओम स्वस्ति न इंद्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टदेवे स्वस्ति नो बृहस्पतिर्दधातु। ओम तन्मामवतु तदवक्तारमवतु अवतु माम अवतु वक्तारम। ओम शांति शांति शांति। ओम सर्वे वै देवा देवी मुपतः त्वः कासि त्वं महादेवीति साब्रवीत् अहम् ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत शून्यञ्च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत वेदोऽहम वेदोऽहं विद्याहम विद्याहम् अजाहमनजाहम् अधश्चोर्ध्वञ्च त्रियक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणा उभौ विभर्मि अहमिन्द्राग्नि अहमश्विना उभौ अहं सोमं त्वष्टारं पूषणं भगं ददामि अहं विष्णुमरुक्रमं ब्रह्माणमुत्तप्रजापतिं दधामि अहं ददामि त्रिविणं भविष्मते सुप्राव्ययजमानाय सुनुवते अहं राष्ट्रीसङ्गमनीवसूनां चिकितुषी प्रथमायज्ञियानाम् अहं सुवे पितरमस्य मूर्धन्मम यो निरप्स्वन्तः समुद्रे य एवं वेदा स्वदेवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मतां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले चुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरां नाशयित्र्यै ते नमः। देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेशमूर्जन्दुहाना धेनुर्वागस्मानुपसृष्टतैतु कालरात्रीं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरम् सरस्वतीमतिदिन्दक्षदुहितरं नमामः पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्यजनिष्टदक्षया दुहिता तवा तान् देवा अन्वराजन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहाहौसा मातरश्चाब्रमिन्द्रः पुनर्गुहा सकला मायया चा पुरुषचैचा विश्वमातादिविद्यो एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेदसशोकं तरति। नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टौवसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपा असोमपाश्च सैषा यातु धाना असुरा रक्षांसि पशा चा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तानहं प्रणमामि नित्यम् पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियदीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम्
एवमेकाक्षरं ब्रह्म यतशुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसूस्तस्माच्छष्टवक्रसमन्वितम् सूर्यो वामश्रोत्रबिन्दुसंयुक्ताष्टतृतीयकः नारायणेन सम्मिश्रो वायुश्चादारयुक्ततः विच्चेन वार्णकोर्णकोर्णस्यान्महानानन्ददायकः बृहत्पुण्डरीकमध्यस्थां प्रातःसूर्यसमप्रभां पाशाङ्क्षधरां सौम्यां वरदाभयहस्तकाम् त्रिनेत्रां रक्तवसनां भक्तकामदुहां भजे नमामि त्वां महादेवी महाभयविनाशिनी महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्षन्नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननन्नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते ज्ञेयानन्तलक्षादेकानेकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीताशु ज्ञानाशून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तान् दुर्गान् दुर्गमान् देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदमथर्वशीर्षंयोधीते सपञ्चाथर्वशीर्षफलजपफलमवाप्नोति इदमथर्वशीर्षं ज्ञात्वा जोर्चां स्थापयति शतलक्षं प्रजप्त्वापि दोर्चा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विधिस्मृतः दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्याः प्रसादतः सायमधीयानो दिवसकृतं वापन्नाशयति प्रातर्धीयानो रात्रिकृतं वापन्नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयसन्ध्यायां जप्त्वा वाक् सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवतासान्नित्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति जयेवं वेदा इत्यमनुषत् ॐ भद्रं कृणेभिश्रुणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गै सुष्ठुवांसस्तनूभिर्व्यषेम देवै तञ्जदायु ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्षो अरिष्टदेवी स्वस्ति नो बृहस्पतिर्दधातु ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहे तेजस्विनापतितमस्तु मा विद्विषावहे ॐ शान्ति शान्ति शान्तिः जगदम्ब उदयोस्तु।